गुंसुवः। ॐ महः। ॐ महः। ॐ जनः। ॐ जनः। ॐ तपः। ॐ तपः। ॐ सत्यम्। ॐ सत्यम्। ॐ तत्सवितुर्वरेण्यम्। ॐ तत्सवितुर्वरेण्यम्। भर्गो देवस्य धीमहि। भर्गो देवस्य धीमहि। धियो यो नः प्रचोदयात्। धियो यो नः प्रचोदयात्। ओमापः। ओमापः। ज्योतिरसः। ज्योतिरसः। अमृतं ब्रह्म। अमृतं ब्रह्म। भूर्भुवः सुवरो। भूर्भुवः सुवरो। मम। मम। उपात्त। उपात्त। दुरितक्षयद्वारा। दुरितक्षयद्वारा। श्रीपरमेश्वरमुद्दिश्य। श्रीपरमेश्वरमुद्दिश्य। श्रीपरमेश्वरप्रीत्यर्थं। श्रीपरमेश्वरप्रीत्यर्थं। शुभे। शुभे। शोभने। शोभने। मुहूर्ते। मुहूर्ते। श्रीमहाविष्णोः। श्रीमहाविष्णोः। आज्ञया। आज्ञया। प्रवर्तमानस्य। प्रवर्तमानस्य। अद्य। अद्य। ब्रह्मणः। ब्रह्मणः। द्वितीयपरार्धे। द्वितीयपरार्धे। श्वेतवराहकल्पे। श्वेतवराहकल्पे। वैवस्वतमन्वन्तरे। वैवस्वतमन्वन्तरे। कलियुगे। कलियुगे। प्रथमपादे। प्रथमपादे। जम्बूद्वीपे। जम्बूद्वीपे। भरतवर्षे। भरतवर्षे। भरतखण्डे। भरतखण्डे। मेरोः। मेरोः। दक्षिणदिग्भागे। दक्षिणदिग्भागे। श्रीशैलस्य। श्रीशैलस्य। ईशान्यप्रदेशे। ईशान्यप्रदेशे। कृष्णागोदावर्योः। कृष्णागोदावर्योः। मध्यदेशे। मध्यदेशे। समस्तदेवता। समस्तदेवता। ब्राह्मण। ब्राह्मण। हरिहर। हरिहर। गुरुचरण। गुरुचरण। सन्निधौ। सन्निधौ। अस्मिन्। अस्मिन्। वर्तमान। वर्तमान। व्यावहारिक। व्यावहारिक। चान्द्रमान। चान्द्रमान। श्री। श्री। पार्थिवनाम संवत्सरे। पार्थिवनाम संवत्सरे। दक्षिणायने। दक्षिणायने। ग्रीष्म ऋतौ। ग्रीष्म ऋतौ। आषाढमासे। आषाढमासे। शुक्लपक्षे। शुक्लपक्षे। पूर्णिमायाम्। पूर्णिमायाम्। बृहस्पतिवासरे। बृहस्पतिवासरे। शुभनक्षत्रे। शुभनक्षत्रे। शुभयोगे। शुभयोगे। शुभकरण। शुभकरण। एवं गुण। एवं गुण। विशेषण। विशेषण। विशिष्टायाम्। विशिष्टायाम्। शुभतिथौ। शुभतिथौ। श्रीपरमेश्वरमुद्दिश्य। श्रीपरमेश्वरमुद्दिश्य। श्रीपरमेश्वरप्रीत्यर्थं। श्रीपरमेश्वरप्रीत्यर्थं। प्रातः सन्ध्यामुपासिष्ये। प्रातः सन्ध्यामुपासिष्ये। आपोहिष्ठ। आपोहिष्ठ। मयो भुवः। मयो भुवः। तान ऊर्जे। तान ऊर्जे। दधातन। दधातन। महेरणाय। महेरणाय। चक्षसे। चक्षसे। यो वः शिवतमो रसः। यो वः शिवतमो रसः। तस्य भाजयते हनः। तस्य भाजयते हनः। उशतीरिव। उशतीरिव। मातरः। मातरः। तस्मा अरङ्ग। तस्मा अरङ्ग। मामवः। मामवः। यस्य क्षयाय। यस्य क्षयाय। जिन्वथ। जिन्वथ। आपो। आपो। जनयथाचनः। जनयथाचनः। सूर्यश्च। सूर्यश्च। मामन्युश्च। मामन्युश्च। मन्युपतयश्च। मन्युपतयश्च। मन्युकृतेभ्यः। मन्युकृतेभ्यः। पापेभ्यो। पापेभ्यो। रक्षन्ताम्। रक्षन्ताम्। यद्रात्र्या। यद्रात्र्या। पापमकारुषम्। पापमकारुषम्। मनसा वाचा। मनसा वाचा। हस्ताभ्याम्। हस्ताभ्याम्। पद्भ्या। पद्भ्या। मुदरेण शिष्ण्या। रात्रिस्तदव। लुम्पतु। यत्किञ्च। दुरितं मयि। इदमहम्। माममृत योनौ। सूर्ये ज्योतिषि। जुहोमि स्वाहा। आपः पुनन्तु। पृथिवीम्। पृथिवी। पूता। पुनातु माम्। पुनन्तु। ब्रह्मणस्पतिः। ब्रह्मपूता। पुनातु माम्। यदुच्छिष्टम्। अभोज्यम्। यद्वा। दुश्चरितम्। मम। सर्वं पुनन्तु। मामापो। सताञ्च। प्रतिग्रहग् स्वाहा। अग्निश्च। मामन्युश्च। मन्युपतयश्च। मन्युकृतेभ्यः। पापेभ्यो। रक्षन्ताम्। यदह्ना। पापमकारुषम्। मनसा वाचा। हस्ताभ्याम्। पद्भ्याम्। उदरेण। शिष्ण्या। अहस्तदव लुम्पतु। यत्किञ्च। दुरितं। मयि। इदमहम्। माममृत योनौ। सत्ये ज्योतिषि। जुहोमि स्वाहा। त्रिराचामेत्। द्विः परिमृज्य। सकृदुपस्पृश्य। यत्सव्यं पाणिम्। पादौ। प्रोक्षति शिरः। चक्षुषि। नासिके। श्रोत्रे। दधिक्रावण्णो। अकारिषम्। जिष्णोरश्वस्य। वाजिनः। सुरभिनो। मुखाकरत्। प्रण आयुगुंषि। तारिषत्। आपोहिष्ठा। मयो भुवः। तान ऊर्जे। दधातन। महेरणाय। चक्षसे। योवः। शिवतमो रसः। तस्य भाजयते हनः। उशतीरिव। मातरः। तस्मा। अरङ्गमामवः। यस्य क्षयाय। जिन्वथ। आपो जनयथाचनः हिरण्यवर्णाः शुचयः पावकाः यासु जातः कश्यपो यास्विन्द्रः अग्निया गर्भं दधिरे विरूपाः तान आपः शग्नस्योना भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानां मधुश्च्युतः शुचयो याः पावकाः तान आपः शग्मस्योना भवन्तु यासां।